ॐ श्रौत्रार्हन्ति चणैरुण्णैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 18 पाठः गतपाठः प्रवृत्तः। अस्मिन् 18 पाठे तत्र प्रसङ्गानुरोधेन विगतपाठे एव आरब्धस्य सत्यापपाशरूपवीणा इत्यादि सूत्रस्य उदाहरणानां कथनं तत्र विशेषः च यः वर्तते तस्य प्रतिपादनं यदारब्धं तस्य एव अनुवर्तनं गतपाठे अपि प्रवृत्तं। तत्र च आदौ तावत् सूत्रे विद्यमानं तूलशब्दमादाय तत्र अनुतूलयति, तूलेन अनुकृष्णाति, अनुतूलयति इति उदाहरणम् अस्य पदद्वयेपि सर्वाणि उदाहरणानि सर्वेषु लकारेषु। किञ्च तस्य अर्थोऽपि उक्तः, तृणाग्रं तूलेन अनुघट्टयति इति अर्थो भवति इत्युक्तम्। ततश्च श्लोकैः उपस्तौति उपश्लोकयति, यतः अग्रिमशब्दः तूलशब्दोत्तरं श्लोकशब्दः वर्तते सूत्रे इति कृत्वा। ततः सेनया अभियाति अभिषेणयति, अत्र उपसर्गासनोति इति षत्वं स्मारितम्। अभ्यषेणयत् इत्यत्र प्राक्सितादड्व्यवायेऽपि इत्यनेन षत्वं भवति, अड्व्यवाये सत्यपि इति स्मारितम्। ततश्च तत्र ण्यन्तात् सनि अपि स्थादिष्वभ्यासेन चाभ्यासस्य इत्यनेन सकारद्वयस्यापि षत्वं भवति, सनः सकारस्य तु भवत्येव इति कृत्वा अभिशिषेण यिषति इत्यादीनि रूपाणि तत्र अस्माभिः साधितानि। ततश्च सूत्रे लोमन् इति शब्दम् आदाय अग्रिमं रूपम् उक्तं, लोमानि अनुमार्ष्टि अनुलोमयति इति। ततः त्वच संवरणे अस्मात् घप्रत्यये सति त्वचा इति अकारान्तः शब्दः साध्यते, तस्मात् ततः त्वचं गृह्णाति इत्येतस्मिन् अर्थे त्वचयति इत्यादीनि रूपाणि भवन्ति इति पठितं। ततः वर्मणा सन्नह्यति संवर्मयति इति अग्रिमं रूपं पठितं। ततश्च अग्रिमः शब्दः सूत्रे वर्ण इति भवति, अतः वर्णं गृह्णाति इत्येतस्मिन् अर्थे तत्र वर्णयति इति रूपम् अस्माभिः पठितं। नाम वर्णि इति रामधातोः रूपाणि अस्माभिः उच्यमानानि सन्ति, अस्य लटि लिटि च रूपाणि अस्माभिः उक्तानि सन्ति। गतपाठे व्याख्यायाः पङ्क्तयः इमाः प्रवृत्ताः। अभिशिषेण यिषति अभिषेणि इति ण्यन्तात् सनि रूपं, ननु त्वचं गृह्णाति त्वचयति इति कथम्? त्वच्छब्दात् चकारान्तात् णिचि टिलोपे त्वचयति इत्यापत्तेः इत्यतः त्वचेति त्वचसंवरणे इत्यस्मात् पुंसि संज्ञायां घप्रायेण इति घप्रत्यय इत्यर्थः इति एतावान् अथवा एतावत्पर्यन्तः च व्याख्यायाः भागः अस्माभिः पठितः। अयम् अस्माकं क्रमे तत्र 18 पाठः नामधातुप्रकरणस्य अस्य प्रवृत्तः। अधुना तावत् अस्माकं क्रमे 19 पाठः नामधातुप्रकरणस्य अस्य आरब्धो भवति। तत्र
वर्णि इति नामधातोः अवशिष्टानि लुट आरभ्य यानि रूपाणि तानि अपि वदामः। तत्र लुटि परस्मैपदपक्षे वर्णयिता वर्णयितारौ वर्णयितारः वर्णयितासे वर्णयितासि वर्णयितास्थः वर्णयितास्था वर्णयितास्मि वर्णयितास्वः वर्णयितास्मः। आत्मनेपदपक्षे वर्णयिता वर्णयितारौ वर्णयितारः वर्णयितासे वर्णयितासाथे वर्णयिताद्वे वर्णयिताहे वर्णयितास्वहे वर्णयितास्महे। लुटि परस्मैपदपक्षे वर्णयिष्यति वर्णयिष्यतः वर्णयिष्यन्ति वर्णयिष्यसि वर्णयिष्यत्थः वर्णयिष्यथो वर्णयिष्यामि वर्णयिष्यावः वर्णयिष्यामः। आत्मनेपदपक्षे वर्णयिष्यते वर्णयिष्येते वर्णयिष्यन्ते वर्णयिष्यसे वर्णयिष्येथे वर्णयिष्यद्वे वर्णयिष्ये वर्णयिष्यावहे वर्णयिष्यामहे। ततः लोटि परस्मैपदपक्षे वर्णयतु वर्णयतात् वर्णयतां वर्णयन्तु वर्णय वर्णयतात् वर्णयतं वर्णयत वर्णयानि वर्णयाव वर्णयाम। आत्मनेपदपक्षे वर्णयतां वर्णयेतां वर्णयन्तां वर्णयस्व वर्णयेथां वर्णयध्वं वर्णयै वर्णयावहै वर्णयामहै। ततः लङि परस्मैपदपक्षे अवर्णयत् अवर्णयताम् अवर्णयन् अवर्णयः अवर्णयतम् अवर्णयत अवर्णयम् अवर्णयाव अवर्णयाम। आत्मनेपदपक्षे अवर्णयत अवर्णयेताम् अवर्णयन्त अवर्णयथाः अवर्णयेथाम् अवर्णयध्वम् अवर्णये अवर्णयावहि अवर्णयामहि। विधिलिङ्गि परस्मैपदपक्षे वर्णयेत् वर्णयेतां वर्णयेयुः वर्णयेः वर्णयेतं वर्णयेत वर्णयेयं वर्णयेव वर्णयेम। आत्मनेपदपक्षे वर्णयेत वर्णयेयातां वर्णयेरन् वर्णयेथाः वर्णयेयाथां वर्णयेध्वं वर्णयेय वर्णयेवहि वर्णयेमहि। आशीलिङ्गि परस्मैपदपक्षे वर्ण्यात् वर्ण्यास्तां वर्ण्यासुः वर्ण्याः वर्ण्यास्तं वर्ण्यास्त वर्ण्यासं वर्ण्यास्व वर्ण्यास्म। आत्मनेपदपक्षे वर्णयिषीष्ट वर्णयिषीयास्तां वर्णयिषीरन् वर्णयिषीष्ठाः वर्णयिषीयास्थां वर्णयिषीढ्वं वर्णयिषीय वर्णयिषीवहि वर्णयिषीमहि। ततः लुङि परस्मैपदपक्षे अववर्णत् अववर्णताम् अववर्णन् अववर्णः अववर्णतम् अववर्णत अववर्णम् अववर्णाव अववर्णाम। आत्मनेपदपक्षे अववर्णत अववर्णेताम् अववर्णन्त अववर्णथाः अववर्णेथाम् अववर्णध्वम् अववर्णे अववर्णावहि अववर्णामहि। लृङि परस्मैपदपक्षे अवर्णयिष्यत् अवर्णयिष्यताम् अवर्णयिष्यन् अवर्णयिष्यः अवर्णयिष्यतम् अवर्णयिष्यत अवर्णयिष्यम् अवर्णयिष्याव अवर्णयिष्याम। आत्मनेपदपक्षे अवर्णयिष्यत अवर्णयिष्येताम् अवर्णयिष्यन्त अवर्णयिष्यथाः अवर्णयिष्येथाम् अवर्णयिष्यध्वम् अवर्णयिष्ये अवर्णयिष्यावहि अवर्णयिष्यामहि। इमानि अत्र रूपाणि भवन्ति। ततः अग्रे किमुच्यते पश्यामः। तत्र चूर्णैः एवम् अग्रे चूर्ण इति शब्दः अस्ति खलु। सत्यापपाशरूपवीणाश्लोकसेनालोमत्वचवर्मवर्णचूर्ण एवम् अन्तिमशब्दः। तदनन्तरं तु चुरादिभ्याणिच् इत्युक्तं चुरादिभ्याणिच् तु अस्माभिः पूर्वं पठितः एव अस्ति। चूर्णैः अवध्वंसते अवचूर्णयति इति चूर्णं कृत्वा नाशं करोति इति एतादृशे अर्थे अव उपसर्गपूर्वकचूर्ण इति शब्दात् णिचि तिलोपादिकं कृत्वा अवचूर्णि इति अत्र अण्यन्तः धातुः भवति। अस्य तत्र लटि रूपाणि वदामः। लटि परस्मैपदपक्षे अवचूर्णयति अवचूर्णयतः अवचूर्णयन्ति अवचूर्णयसि अवचूर्णयत्थः अवचूर्णयथ अवचूर्णयामि अवचूर्णयावः अवचूर्णयामः। आत्मनेपदपक्षे अवचूर्णयते अवचूर्णयेते अवचूर्णयन्ते अवचूर्णयसे अवचूर्णयेथे अवचूर्णयध्वे अवचूर्णये अवचूर्णयावहे अवचूर्णयामहे। ततः लिटि
परस्मैपदपक्षे अवचूर्णयाञ्चकार अवचूर्णयाञ्चक्रतुः अवचूर्णयाञ्चक्रुः अवचूर्णयाञ्चकर्थ अवचूर्णयाञ्चक्रतुः अवचूर्णयाञ्चक्र अवचूर्णयाञ्चकार अवचूर्णयाञ्चकर अवचूर्णयाञ्चकृप अवचूर्णयाञ्चकृम बहुविलिटि अवचूर्णयां बभूव अवचूर्णयां बभूवतुः अवचूर्णयां बभूवुः अवचूर्णयां बभूविथ अवचूर्णयां बभूवथुः अवचूर्णयां बभूव अवचूर्णयां बभूव अवचूर्णयां बभूविव अवचूर्णयां बभूविम असिलिटि अवचूर्णयामास अवचूर्णयामासतुः अवचूर्णयामासुः अवचूर्णयामासिथ अवचूर्णयामासथुः अवचूर्णयामास अवचूर्णयामास अवचूर्णयामासिव अवचूर्णयामासिम लुटि परस्मैपदपक्षे अवचूर्णयिता अवचूर्णयितारौ अवचूर्णयितारः अवचूर्णयितासि अवचूर्णयितास्थः अवचूर्णयितास्थ अवचूर्णयितास्मि अवचूर्णयितास्वः अवचूर्णयितास्मः आत्मनेपदपक्षे अवचूर्णयिता अवचूर्णयितारौ अवचूर्णयितारः अवचूर्णयितासे अवचूर्णयितासाथे अवचूर्णयिताद्वे अवचूर्णयिताहे अवचूर्णयितास्वहे अवचूर्णयितास्महे ततः लृटि परस्मैपदपक्षे अवचूर्णयिष्यति अवचूर्णयिष्यतः अवचूर्णयिष्यन्ति अवचूर्णयिष्यसि अवचूर्णयिष्यत्थः अवचूर्णयिष्यथ अवचूर्णयिष्यामि अवचूर्णयिष्यावः अवचूर्णयिष्यामः आत्मनेपदपक्षे अवचूर्णयिष्यते अवचूर्णयिष्येते अवचूर्णयिष्यन्ते अवचूर्णयिष्यसे अवचूर्णयिष्येथे अवचूर्णयिष्यध्वे अवचूर्णयिष्ये अवचूर्णयिष्यावहे अवचूर्णयिष्यामहे लोटि परस्मैपदपक्षे अवचूर्णयतु अवचूर्णयतात् अवचूर्णयताम् अवचूर्णयन्तु अवचूर्णय अवचूर्णयतात् अवचूर्णयतम् अवचूर्णयत अवचूर्णयम् अवचूर्णयाव अवचूर्णयाम आत्मनेपदपक्षे अवचूर्णयताम् अवचूर्णयेताम् अवचूर्णयन्ताम् अवचूर्णयस्व अवचूर्णयेथाम् अवचूर्णयध्वम् अवचूर्णयै अवचूर्णयावहै अवचूर्णयामहै लङि परस्मैपदपक्षे अवचूर्णयत् अवचूर्णयताम् अवचूर्णयन् अवचूर्णयः अवचूर्णयतम् अवचूर्णयत अवचूर्णयम् अवचूर्णयाव अवचूर्णयाम आत्मनेपदपक्षे क्षन्तव्यः अवाचूर्णयति यतोहि आडजादिनाम् आटश्च इति अपि भविष्यति खलु अतः अवाचूर्णयत् अवाचूर्णयताम् अवाचूर्णयन् अवाचूर्णयत् अवाचूर्णयः अवाचूर्णयतम् अवाचूर्णयत अवाचूर्णयम् अवाचूर्णयाव अवाचूर्णयाम इति परस्मैपदपक्षे आत्मनेपदपक्षे अवाचूर्णयत अवाचूर्णयेताम् अवाचूर्णयन्त अवाचूर्णयथाः अवाचूर्णयेथाम् अवाचूर्णयध्वम् अवाचूर्णये अवाचूर्णयावहि अवाचूर्णयामहि ततः विधिलिङि परस्मैपदपक्षे अवचूर्णयेत् अवचूर्णयेताम् अवचूर्णयेयुः अवचूर्णयेः अवचूर्णयेतम् अवचूर्णयेत अवचूर्णयेयम् अवचूर्णयेव अवचूर्णयेम आत्मनेपदपक्षे अवचूर्णयेत अवचूर्णयेयाताम् अवचूर्णयेरन् अवचूर्णयेथाः अवचूर्णयेयाथाम् अवचूर्णयेध्वम् अवचूर्णयेय अवचूर्णयेवहि अवचूर्णयेमहि ततः आशीलिङि परस्मैपदपक्षे अवचूर्ण्यात् अवचूर्ण्यास्ताम् अवचूर्ण्यासुः अवचूर्ण्याः अवचूर्ण्यास्तम् अवचूर्ण्यास्ता अवचूर्ण्यासम् अवचूर्ण्यास्व अवचूर्ण्यास्म आत्मनेपदपक्षे अवचूर्णयिषीष्ट अवचूर्णयिषीयास्ताम् अवचूर्णयिषीरन् अवचूर्णयिषीष्ठ एवम् अवचूर्णयिषीष्ठाः अवचूर्णयिषीयास्थाम् अवचूर्णयिषीढ्वम् अवचूर्णयिषीय अवचूर्णयिषीवहि अवचूर्णयिषीमहि लुङि परस्मैपदपक्षे अवाचुचूर्णत् अवाचुचूर्णताम् अवाचुचूर्णन् अवाचुचूर्णः अवाचुचूर्णतम् अवाचुचूर्णत अवाचुचूर्णम् अवाचुचूर्णाव अवाचुचूर्णाम आत्मनेपदपक्षे अवाचुचूर्णत अवाचुचूर्णेताम् अवाचुचूर्णन्त अवाचुचूर्णथाः अवाचुचूर्णेथाम् अवाचुचूर्णध्वम् अवाचुचूर्णे अवाचुचूर्णावहि अवाचुचूर्णामहि आशीलिङि परस्मैपदपक्षे अवाचूर्णयिष्यत् अवाचूर्णयिष्यताम् अवाचूर्णयिष्यन्
अवाचूर्णयिष्यः अवाचूर्णयिष्यतम् अवाचूर्णयिष्यत अवाचूर्णयिष्यम् अवाचूर्णयिष्याव अवाचूर्णयिष्याम। आत्मनेपदपक्षे अवाचूर्णयिष्यत अवाचूर्णयिष्येताम् अवाचूर्णयिष्यन्त अवाचूर्णयिष्यथाः अवाचूर्णयिष्येथाम् अवाचूर्णयिष्यध्वम् अवाचूर्णयिष्ये अवाचूर्णयिष्यावहि अवाचूर्णयिष्यामहि इति अत्र इमानि रूपाणि भवन्ति। अग्रे किं कथयति? इष्टवत् इति व्याख्याता कथयति पुंवद्भावादयः इति। मूले पश्यन्तु, इष्टवत् इति अतिदेशात् पुंवद्भावादयः एवं खलु। प्रातिपदिकार्थात्वर्थे बहुलमिष्टवच्च इति उच्यते खलु। अतः बहुलम् इष्टवद्भावः भवति तत्र, नाम इष्टवद्भावः नाम अतिदेशः सः, अतः पुंवद्भावादयः प्रवर्तन्ते इति। तत्र अग्रे कथयति आदिना रभावटिलोपादिग्रहणम् अचिरऋतः इत्यादि रभावः अपि टिलोपादि टेः इति टिलोपादिकमपि अत्र ग्राह्यम् इति भावः। समीचीनं। ततः कथयति अग्रे उदाहरति एतयति एनीमाचष्टे एतयति नाम तत्कृताचष्टे इत्यस्मिन् अर्थे कथयति। तर्हि एनी अम् णिच् एवं खलु, अमः लुक् एनी इ। ततः भस्याढे व्याख्यातः कथयति भस्याढे इति पुंवत्वस्य इष्ठनि प्रवृत्तेः भस्याढे तद्धिते इत्यनेन इष्ठनि परतः पुंवत्वस्य प्रवृत्तिः भवति। खलु कथयति इष्ठनि प्रवृत्तेः णावपि तस्य अतिदेशात्, यतो इष्टवद्भावः इति अतिदेशः कृतः अस्ति खलु, अतः णावपि अस्य पुंवद्भावस्य प्रवृत्तिः भवति। अतिदेशात् कथयति वर्णादनुदात्तातोपधात्तोनः इति स्त्रीप्रत्ययस्य तत्सन्नियोगशिष्टनत्वस्य च निवृत्तौ, यतः पुंवद्भावः जातः चेत् स्त्रीप्रत्ययं निमित्तीकृत्य यः नाम एवं स्त्रीलिङ्गं निमित्तीकृत्य यः प्रत्ययः आयाति सः निवृत्तः भवति। तत्संयोगशिष्टन्नत्वमपि निवृत्तं भवति, यच्च वर्णादनुदात्तातोपधात्तोनः इत्यनेन विधीयते। एवं खलु कथयति निवृत्तौ। तर्हि किं मूलतः एतशब्दः एव अवशिष्टः। कथयति एतशब्दे तकारात् अकारस्य टिलोपे टेः इत्यनेन, यतोहि इष्टवद्भावः कृतः अस्ति, टिलोपे इति भावः। एवं खलु। अतः एति इति वस्तुतः ण्यन्तः अत्र धातुः जायते। णिचश्च इत्येतस्य तु प्रवृत्तिः भवत्येव। अतः अत्र आदौ रूपाणि वदामः, ततः अग्रे के विशेषाः उच्यमानाः सन्ति तानपि पठिष्यामः। तत्र लटि परस्मैपदपक्षे एतयति एतयतः एतयन्ति एतयसि एतयत्थः एतयथ एतयामि एतयावः एतयामः। आत्मनेपदपक्षे एतयते एतयेते एतयन्ते एतयसे एतयेथे एतयध्वे एतये एतयावहे एतयामहे। ततः लिटि परस्मैपदपक्षे एतयांचकार एतयांचक्रतुः एतयांचक्रुः एतयांचकर्थ एतयांचक्रतुः एतयांचक्र एतयांचकार एतयांचक्र एतयांचकृव एतयांचकृम। ततः भुवि लिटि एतयां बभूव एतयां बभूवतुः एतयां बभूवुः एतयां बभूविथ एतयां बभूवत्थुः एतयां बभूव एतयां बभूव एतयां बभूविव एतयां बभूविम।
असिलिटि एतयामास एतयामासतुः एतयामासुः एतयामासिथ एतयामासथुः एतयामास एतयामास एतयामासिव एतयामासिम। आत्मनेपदपक्षे एतयांचक्रे एतयांचक्राते एतयांचक्रिरे एतयांचक्रुषे एतयांचक्राथे एतयांचक्रुड्भे एतयांचक्रे एतयांचक्रुवहे एतयांचक्रिमहे। ततः लुटिपरस्मैपदपक्षे एतयिता एतयितारौ एतयितारः एतयितासि एतयितास्थः एतयितास्थ एतयितास्मि एतयितास्वः एतयितास्मः। आत्मनेपदपक्षे एतयिता एतयितारौ एतयितारः एतयितासे एतयितासाथे एतयिताद्वे एतयिताहे एतयितास्वहे एतयितास्महे। ततः लृटि परस्मैपदपक्षे एतयिष्यति एतयिष्यतः एतयिष्यन्ति एतयिष्यसि एतयिष्यत्थः एतयिष्यथ एतयिष्यामि एतयिष्यावः एतयिष्यामः। आत्मनेपदपक्षे एतयिष्यते एतयिष्येते एतयिष्यन्ते एतयिष्यसे एतयिष्येथे एतयिष्यध्वे एतयिष्ये एतयिष्यावहे एतयिष्यामहे। ततः लोटिपरस्मैपदपक्षे एतयतु एतयतात् एतयताम् एतयन्तु एतय एतयतात् एतयतम् एतयत एतयानि एतयाव एतयाम। आत्मनेपदपक्षे एतयताम् एतयेताम् एतयन्ताम् एतयस्व एतयेथाम् एतयध्वम् एतयै एतयावहै एतयामहै। आडजादिनामाटश्चेति स्मर्तव्यं लङि लुङि लृङि च। अतः परस्मैपदपक्षे ऐतयत् ऐतयत्ताम् ऐतयन् ऐतयः ऐतयतम् ऐतयत ऐतयम् ऐतयाव ऐतयाम। आत्मनेपदपक्षे ऐतयत ऐतयेताम् ऐतयन्त ऐतयथाः ऐतयेथाम् ऐतयध्वम् ऐतये ऐतयावहि ऐतयामहि। ततः विधिलिङि परस्मैपदपक्षे एतयेत् एतयेयाताम् नैव एतयेत् एतयेताम् एतयेयुः एतयेः एतयेतम् एतयेत एतयेयम् एतयेव एतयेम। आत्मनेपदपक्षे एतयेत एतयेयाताम् एतयेरन् एतयेथाः एतयेयाथाम् एतयेध्वम् एतयेय एतयेवहि एतयेमहि। ततः आशीलिङि परस्मैपदपक्षे एत्यात् एत्यास्ताम् एत्यासुः एत्याः एत्यास्तम् एत्यास्ता एत्यासम् एत्यास्व एत्यास्म। आत्मनेपदपक्षे एतयीशीष्ट एतयीशीयास्ताम् एतयीशीरन् एतयीशीष्ठाः एतयीशीयास्थाम् एतयीशीढ्वम् एतयीशीय एतयीशीवहि एतयीशीमहि। ततः लुङि परस्मैपदपक्षे ऐतितत् ऐतितताम् ऐतितन् ऐतितः ऐतिततम् ऐतितत ऐतितम् ऐतिताव ऐतिताम। आत्मनेपदपक्षे ऐतितत् ऐतित ऐतितत ऐतितत ऐतिततेताम् ऐतिततन्त ऐतितथाः ऐतिततेथाम् ऐतिततध्वम् ऐतितते ऐतितावहि ऐतिततामहि। लृङि परस्मैपदपक्षे ऐतयिष्यत् ऐतयिष्येताम् ऐतयिष्यत् ऐतयिष्यताम् ऐतयिष्यन् ऐतयिष्यः ऐतयिष्यतम् ऐतयिष्यत ऐतयिष्यम् ऐतयिष्याव ऐतयिष्याम। सम्यक्। ततः आत्मनेपदपक्षे ऐतयिष्यत ऐतयिष्येताम् ऐतयिष्यन्त ऐतयिष्यथाः ऐतयिष्येथाम् ऐतयिष्यध्वम् ऐतयिष्ये ऐतयिष्यावहि ऐतयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे इदानीं कथयति व्याख्याता कथयति ननु एनी शब्दातृणौ टिलोपेन स्त्रीप्रत्ययनिवृत्तौ तत्सन्नियोगशिष्टनत्वस्यापि निवृत्तौ एतयति इति सिद्ध्यति एतयति इति सिद्ध्यति इति अस्वरसात् पुंवदभावे उदाहरणान्तरमाह इति कथयति। पुनः पुनः एनी शब्दात् णौ टिलोपेन
एवमेव नाम टिलोपः भवति खलु, णौ परतः टिलोपः भवति, ईकारः गच्छति। अतः स्त्रीप्रत्ययस्य निवृत्तिः भवति। ततः पुनः एत् स्त्रीप्रत्ययस्य निवृत्तौ निवृत्तौ सत्यां तत्सन्नियोगशिष्टः नकारः अपि न अवशिष्यते। अतः एतयेति सिद्ध्यत्येव खलु वा न वा? पुंवद्भावस्य उदाहरणत्वेन आचष्टे एतयति इति कथनस्य अपेक्षा का अस्ति? टिलोपः क्रियताम्, ङीपः निवृत्तौ तकारस्यापि नत्वस्यापि निवृत्तिः भविष्यति, एत् इति अवशिष्यते, णिचि सति एति, पुनः एतयति एतयतः एतयन्ति इत्यादीनि रूपाणि लप्स्यन्ते। अतः पुंवद्भावं विनापि एतयति इति रूपं सिद्ध्यति कथयति इति अस्वरसात् पुंवद्भावे उदाहरणान्तरमाह। अतः अत्र तथा स्वारस्यं नास्ति ग्रन्थकारस्य, यतः प्रकृते पुंवद्भावेनापि सिद्ध्यति, टिलोपेनापि सिद्ध्यति, उभयतापि सिद्ध्यति, परन्तु प्रकृते टिलोपेन एव सिद्ध्यति तर्हि पुंवद्भावरूपं गुरुभूतं कार्यं कुतः कर्तव्यम्? अतः पुंवद्भावे सति नाम इष्टपदभावे सति पुंवद्भावत्वात् एतयति इत्यादीन् इति रूपं सिद्ध्यति, अथवा पुंवद्भावे सत्येव सिद्ध्यति इत्यत्र एतयति इति उदाहरणं तथा प्रबलं नास्ति। अतः अस्वारस्यात् यत्र वस्तुतः पुंवद्भावः अपेक्षितः एव, यत्र पुंवद्भावं विना कार्यमेव न सिद्ध्यति, तादृशम् उदाहरणान्तरमाह इति कथयति। किमिति? दारादामिति। सम्यक्। तत्र मूले पश्यामश्चेत् दरदम् आचष्टे दारदयति इति कथयति। दरद् इति कश्चिद् राजा मूलतः कथयति। दरद् इति कश्चन राजा वर्तते, तस्य अपत्यं दारदः। एवं खलु? द्व्यङ्मगधकलिङ्गसूरमसादृणसूत्रं सुष्ठुतया तद्धितेषु अस्माभिः पठितमस्ति। दर्द् अण् आदिवृद्धिः, दारद् अदारदा। सम्यक्। स्त्र्यपत्ये तु दरदोपत्यं, दरदः अपत्यं स्त्री दरत् इत्येव भवति। तत्र यः अण् भवति तस्य अणः पश्यन्तु अग्रे गच्छति। अतश्च इति अणो लुक् भवति। अयं लुगपि अस्माभिः पूर्वं तद्धितेषु सुष्ठु पठितः। सम्यक्। ताम् आचष्टे इत्यर्थे अग्रे कथयति। दरच्छब्दात् णौ, दरद् इत्येव आयातं खलु, तर्हि दरशब्दात् णौ इष्टवत्वात् पुंवत्वेन, एवं खलु, णिचः इष्टपदभावः भवति, अतः तत्र भस्याडेः इत्यनेन पुंवद्भावः भवति। पुंवत्वे स्त्रियाम् इत्यनुवृत्तौ अतश्च इति स्त्रियां विहितस्य अण्प्रत्यय लुको निवृत्तौ, एवं खलु, अण्प्रत्ययस्य लुकः निवृत्तिः भवति। यतो पुंवद्भावः जातः, पुंवद्भावे सति पुनः सः अण् आगत्य तिष्ठति, यः लुक् भवति सः तु स्त्रियामेव भवति। पुंवद्भावे सति तु सः अणस्तिष्ठति एव, एवं खलु। निवृत्तौ दारदशब्दे टेर्लोपे दारयतीति रूपं सिद्ध्यति, एवं खलु। अत्र वस्तुतः पुंवद्भावस्य अपेक्षा अस्ति, यच्च इष्टवद्भावकारणात् लभ्यते, एवं खलु। कथयति पुंवद्भावे तु दरदशब्दस्य टिलोपे सति दरदयतीति पुंवद्भावाभावे, नाम पुंवद्भावः यदि न स्यात् तर्हि दरद इति शब्दस्य टिलोपे सति दरदयतीति स्यात् इति भावः, परन्तु दारदयति इत्येव अपेक्षितम्, एवं खलु। कथयति टिलोपस्य अजादेशत्वेन स्थानिवत्वान्नोपधः वृद्धिः इति।
क्व इदमुच्यमानं वर्तते तत्र पुंवद्भावे सति दरद इति जायते खलु टिलोपे सति दरदयति दरयति क्षन्तव्यः दरयति इति जायते एवमेव इति जायेत इति भावः वस्तुतः दारदयति इति तु साधनीयमस्ति कथयति पुंवद्भावात् दरदशब्दस्य टिलोपे पुंवद्भावाभावे नाम पुंवद्भावः यदि न स्यात् दरशब्दस्य टिलोपे का स्थितिः भवेत् नाम सा एषा अनिष्टा सर्वापि स्थितिः एषा नापेक्षिता दर्दणिच् दर्द इ टिलोपे सति दर् इ दरि दरि इत्येतस्य तर्हि किं भवेत् दरयति इति भावः स्यादिति भावः कथयति टिलोपस्य अजादेशत्वेन एवं खलु स्थानिवत्वात् नोपदः वृद्धिः नाम स्थानिवत् भावः अत्र भवति अतः दर् णिच् इत्यवस्थायां तत्र अत उपधायाः इत्यनेन उपधः वृद्धिः न भवति अतः उपधावृद्ध्यभावे पुनरपि दारयति इति इष्टं रूपं नैव लप्स्यते दारदयति इति तु सूत्रान्न लभ्यते एव इति भावः अपेक्षितं तु दारदयति इति एव अतः पुंवद्भावस्य वस्तुतः प्रयोजनम् अस्मिन्नेव प्रयोगे भवति इति भावः एवं किल नाम स्थानिवत्वान्नोपदः वृद्धिः नाम अजादेशः कथमत्र यतोहि दर्द इत्यत्र अद् इति टिभागः भवति खलु तत्र अच् अपि अस्ति अतः तत्र अचः परस्मिन् पूर्वविधुः इत्यनेन स्थानिवद्भावात् व्यवधानं भवति इति कृत्वा उपदः वृद्धिर्न भवति इति भावः इत्युच्यते समीचीनं रूपाणि कथयामः दारदि इत्येतस्य धातोः तत्र लटि परस्मैपदपक्षे दारदयति दारदयतः दारदयन्ति दारदयसि दारदयथः दारदयथ दारदयामि दारदयावः दारदयामः आत्मनेपदपक्षे दारदयते दारदयेते दारदयन्ते दारदयसे दारदयेथे दारदयध्वे दारदये दारदयावहे दारदयामहे लिटि परस्मैपदपक्षे दारदयाञ्चकार दारदयाञ्चक्रतुः दारदयाञ्चक्रुः दारदयाञ्चकर्थ दारदयाञ्चक्रतुः दारदयाञ्चक्र दारदयाञ्चकार दारदयाञ्चकर दारदयाञ्चकृव दारदयाञ्चकृम भूयिलिटि दारदयां बभूव दारदयां बभूवतुः दारदयां बभूवुः दारदयां बभूविथ दारदयां बभूवथुः दारदयां बभूव दारदयां बभूव दारदयां बभूविव दारदयां बभूविम असिरिटि दारदयामास दारदयामासतुः दारदयामासुः दारदयामासिथ दारदयामासतुः दारदयामास दारदयामास दारदयामासिव दारदयामासिम समीचीनम् आत्मनेपदपक्षे दारदयाञ्चक्रे दारदयाञ्चक्राते दारदयाञ्चक्रिरे दारदयाञ्चकृषे दारदयाञ्चक्राथे दारदयाञ्चकृड्वे दारदयाञ्चक्रे दारदयाञ्चकृवहे दारदयाञ्चकृमहे ततः भुवि नैव अग्रे लुटि परस्मैपदपक्षे दारदयिता दारदयितारौ दारदयितारः दारदयितासि दारदयितास्थः दारदयितास्थ दारदयितास्मि दारदयितास्वः दारदयितास्मः ततः आत्मनेपदपक्षे दारदयिता दारदयितारौ दारदयितारः दारदयितासे दारदयितासाथे दारदयिताद्वे दारदयिताहे दारदयितास्वहे दारदयितास्महे ततः लृटि परस्मैपदपक्षे दारदयिष्यति दारदयिष्यतः दारदयिष्यन्ति दारदयिष्यसि दारदयिष्यत्थः दारदयिष्यथ दारदयिष्यामि दारदयिष्यावः दारदयिष्यामः आत्मनेपदपक्षे दारदयिष्यते दारदयिष्येते दारदयिष्यन्ते दारदयिष्यसे दारदयिष्येथे दारदयिष्यध्वे दारदयिष्ये दारदयिष्यावहे दारदयिष्यामहे ततः लोटि परस्मैपदपक्षे दारदयतु दारदयतात् दारदयतां दारदयन्तु दारदय
दारदयता दारदयतं दारदयता दारदयानि दारदयाव दारदयाम आत्मनेपदपक्षे दारदयतां दारदयतां दारदयेतां दारदयन्तां दारदयस्व दारदयेतां दारदयध्वं दारदयै दारदयावहै दारदयामहै। ततः लङि परस्मैपदपक्षे अदारदयत् अदारदयत् अदारदयताम् अदारदयन् अदारदयः अदारदयतन् अदारदयत अदारदयम् अदारदयाव अदारदयाम आत्मनेपदपक्षे अदारदयता अदारदयेताम् अदारदयन्त अदारदयथाः अदारदयेथाम् अदारदयध्वम् अदारदये अदारदयावहि अदारदयामहि। विधिलिङ्गि परस्मैपदपक्षे दारदयेत् दारदयेत् दारदयेतां दारदयेयुः दारदयेः दारदयेतं दारदयेत दारदयेयं दारदयेव दारदयेम आत्मनेपदपक्षे दारदयेत दारदयेयातां दारदयेरन् दारदयेथाः दारदयेयाथां दारदयेध्वं दारदयेय दारदयेवहि दारदयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे दारद्यात् दारद्यास्तां दारद्यासुः दारद्याः दारद्यास्तं दारद्यास्त दारद्यासं दारद्यास्व दारद्यास्म आत्मनेपदपक्षे दारदयिषीष्ट दारदयिषीयास्तां दारदयिषीरन् दारदयिषीष्ठाः दारदयिषीयास्तां दारदयिषीध्वं दारदयिषीय दारदयिषीवहि दारदयिषीमहि। ततः लङि परस्मैपदपक्षे अददारत् नैव लुङि अददारत् अददारताम् अददारन् अददारः अददारतन् अददारता अददारम् अददाराव अददाराम आत्मनेपदपक्षे अददारता अददारेताम् अददारन्ता अददारथाः अददारेथाम् अददारध्वम् अददारे अददारावहि अददारामहि। ततः लृङि परस्मैपदपक्षे अदारदयिष्यत् अदारदयिष्यताम् अदारदयिष्यन् अदारदयिष्यः अदारदयिष्यतम् अदारदयिष्यत अदारदयिष्यम् अदारदयिष्याव अदारदयिष्याम आत्मनेपदपक्षे अदारदयिष्यत अदारदयिष्येताम् अदारदयिष्यन्त अदारदयिष्यथाः अदारदयिष्येताम् अदारदयिष्यध्वम् अदारदयिष्ये अदारदयिष्यावहि अदारदयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः व्याख्याता अग्रे कथयति पृथुं मृदुं भृशं चैव कृशं च दृढमेव च परिपूर्वं वृढं चैव षडेतां रविधौ स्मरेतु इति कथयति। श्लोककारः अयं कः ग्रन्थः इति द्रष्टव्यः। श्लो इत्यनेन तु श्लोकः इति अवगम्यते। ग इत्यनेन द्रष्टव्यम् अयं विषयः मयापि ज्ञातव्यः। यदि भवन्तः अस्य एतेषां सङ्केताक्षराणां पूर्णं नाम जानीयुः तर्हि कृपया मामपि सूचयन्तु इति अहं प्रार्थये। तत्त्वबोधिन्यां तु न किल किमपि उक्तं नास्ति, तत्र किमपि नास्ति। अस्तु भवतु। नाम तत्र पृथुशब्दः मृदुशब्दः भृशशब्दः कृश दृढः परिउत्तरपूर्वक वृढः एते षट् भवन्ति। नाम रविधौ स्मरेत् इति। रविधिः कः रऋतो हलादेर्लघोः तत्र इति एतत् सूत्रम् अस्माभिः पूर्वं पठितमेव वर्तते, एवं किल। तत्र हलादिः लघुः यः रुवर्णः तस्य स्थाने र इति आदेशः भवति। हलादेर्लघोः ऋकारस्य रः स्यात् इष्ठेयस्सु परतः इति
तद्धितेषु क्वचित् अस्माभिः इदं सूत्रं पठितं नैव ततः अपि पूर्वं पठितं वा इति अचिरऋतः शब्दाधिकारे क्वचित् इति न तद्धितेषु एव पठितम् इदं सूत्रं शब्दाधिकारे तु अचिरऋतः इति पठितं सोऽपि एकः रविधिरेव अस्ति परन्तु अत्र तु रऋतो हरादेर्लघु इत्येतस्मिन् इत्येतद्विषये उच्यमानं वर्तते अस्तु आं तर्हि कथयति क्रमेणोदाहरति नाम एते षट् ये वर्तन्ते तान् अत्र उदाहरति क्रमेण इति पृथुमिति मूले पृथुं प्रथयति एवं खलु आचष्टे इति शेषः एवं खलु पृथुः नाम स्थौल्यं स्थौल्यस्य व्याख्यानं करोति इत्येतस्मिन् अर्थे तत्र पृथु इति शब्दात् णिच् प्रत्ययः भवति पृथु इति द्वितीयान्तात् सुब्लुक् इत्यादिकं कृत्वा पृथु इ व्याख्याता कथयति तत्र प्रक्रियां दर्शयति प्रथयति तत्र प्रक्रियां दर्शयति किं वृद्धौ सत्याम् इति मूले पश्यन्तु वृद्धौ सत्यां पूर्वं वा टिलोपः कथयति पृथु इ व्याख्यातारं पश्यामः पृथु इ इति स्थिते परत्वात् वृद्धौ कृतायां टिलोपः अर्थात् पृथौ इ इति वृद्धिः अचुण्यनित्यनेन तदा टिलोपः पृथ् इ कथयति अथवा कृतायाम् अकृतायां च वृद्धौ प्रवृत्त्या नित्यत्वात् वृद्धेः प्राक् टिलोपः अतः नित्यत्वात् टिलोपः आदौ कर्तव्यः इति कथयति उभयथापि ऋतः इति रभावे प्रथयति इति रूपमिति भावः इति वा न वा तत्र लोपे सति तदनन्तरम् अचिरऋतः अत्र विद्यमानः यः ऋवर्णः अस्ति सः हलादिः अस्ति तस्मात् पूर्वं हल् अस्ति पकारः अतः ऋवर्णस्य स्थाने र वर्णः जायते र इति रेफाकारसङ्घातरूपः अकारसङ्घातरूपः र इति आदेशः अतः प्र इति जायते प्रथि इति भवति व्याख्याता कथयति वस्तुतस्तु अकृतायां वृद्धौ उकारस्य लोपः कृतायां तु औकारस्य लोपः तथा च किं कथयति अकृतायां वृद्धौ उकारस्य लोपः भवति सम्यक् कृतायां तु औकारस्य लोपः भवति यदि वृद्धिं कुर्मः सम्यक् कथयति तथा च शब्दान्तरस्य प्राप्नुवन् विधिरनित्यः इति टिलोपः अनित्यः शब्दान्तरस्य प्राप्नुवन् विधिः अनित्यः भवति इति काचित् परिभाषा एवं खलु प्रकृतेपि शब्दान्तरस्य नाम औ इति शब्दान्तरस्य अयं विधिः प्राप्नुवन् अस्ति खलु कः टिलोपः इति उकारस्यापि प्राप्नोति औकारस्यापि प्राप्नोति एतादृशः शब्दान्तरस्य प्राप्यमाणः विधिः अनित्यः भवति इत्युच्यते परिभाषापूर्वं क्वचित् पठिता वा तद्देषु इति स्मरामि अस्तु कथयति ततश्च परत्वात् टिलोपात् प्राग् वृद्धिः एव टिलोपात् प्राग् वृद्धिः एव इति मुण्डमिश्रश्लक्षण इति सूत्रे भाष्ये स्थितं कथयति वृद्धौ सत्यां पूर्वं वा टिलोपः इति मूलं तु कृताकृतप्रसङ्गित्वात् टिलोपस्य नित्यत्वम् अभिप्रेत्य इति बोध्यम् वृद्धौ सत्यां पूर्वं वा इति यत् मूले उक्तं खलु कौमुद्याम् इति कृताकृतप्रसङ्गित्वात् टिलोपस्य नित्यत्वम् इति अभिप्रेत्य कृताकृतप्रसङ्गीयो विधिः सः नित्यः अतः टिलोपस्य नित्यत्वम् अत्र उक्तं वर्तते परन्तु अन्योपि विचारः अत्र अस्ति शब्दान्तरस्य प्राप्नुवन् विधिर्वा भवतु निषेधो वा भवतु इति तत्र आदौ तावत् टिलोपः एव विधेयः नैव आदौ तावत् वृद्धिः एव इति भाष्ये तत्र प्रपञ्चितं वर्तते इति उक्तं समीचीनं भवतु नाम तत्र लुङि कश्चन विशेषः उच्यमानः अस्ति तं विशेषमपि पठित्वा ततः परं युगपदेव रूपाणि कथयिष्यामः कथयति अपि प्रथदिति कथयति वृद्धौ सत्यान् टिलोपे अग्लोपित्वाभावात् सन्वत्वे एवं खलु
वृद्धौ सत्यान् टिलोपे एवम् औ इति जायते खलु तदा औ इति तु अकिनात् नान्त्र भवति खलु वा न वा अतः अग्लोपित्वम् अस्य न जायते तथा चेत् सन्नोल्लघ्निचङ्बरेण ग्लोपे इत्यनेन सन्वद्भावः भवति कथयति सन्नितः इति इत्थमिति भावः कथयति अपप्रथत् इति कथयति वृद्धेः पूर्वं टिलोपेन उकारस्य निवृत्तौ अग्लोपित्वात् सन्वत्व अभावे रूपम् एवं खलु इति कश्चन विशेषः अत्र उच्यमानः वर्तते अग्रे तत्र अबभ्रशत् इत्यपि एकं रूपं दत्तम् अस्ति मूले तत्र अबभ्रशत् अचक्रशत् अदद्रढत् इत्यादीनि रूपाणि सन्ति तत्रापि कथयन् अस्ति अबभ्रशत् इत्यादौ वृद्धेः पूर्वं पश्चाद्वाटिलोपेन अग्लोपित्वान् न सन्वत्वम् इति भावः तत्र सन्वत्वं न भवत्येव इति यतोहि तत्र लघुपरकत्वं न लभ्यते खलु सर्वत्र भ्र क्र द्र एवं रीत्या संयोगपरकत्वम् अस्ति अतः अस्तु लुङि तत्र विशेषः पठितः इदानीम् औजि ढत् इत्यत्र अपि लुङि विशेषः तत्पश्चात् तं विशेषं पठामः आदौ वयं क्रमशः अधुना रूपाणि वदामः आदौ प्रथि इति धातोः रूपाणि तत्र वदामः तत्र लटि परस्मैपदपक्षे प्रथयति प्रथयतः प्रथयन्ति प्रथयसि प्रथयत्थः प्रथयथ प्रथयामि प्रथयावः प्रथयामः आत्मनेपदपक्षे प्रथयते प्रथयेते प्रथयन्ते प्रथयसे प्रथयेथे प्रथयध्वे प्रथये प्रथयावहे प्रथयामहे ततः लिटि परस्मैपदपक्षे प्रथयाञ्चकार प्रथयाञ्चक्रतुः प्रथयाञ्चक्रुः प्रथयाञ्चकर्थ प्रथयाञ्चक्रतुः प्रथयाञ्चक्र प्रथयाञ्चकार प्रथयाञ्चकर प्रथयाञ्चकृप प्रथयाञ्चकृम ततः भुब्लिटि प्रथयां बभूव प्रथयां बभूवतुः प्रथयां बभूवुः प्रथयां बभूविध प्रथयां बभूवथुः प्रथयां बभूव प्रथयां बभूव प्रथयां बभूविव प्रथयां बभूविम असिलिटि प्रथयामासा प्रथयामासतुः प्रथयामासुः प्रथयामासिथ प्रथयामासथुः प्रथयामास प्रथयामासा प्रथयामासिव प्रथयामासिम आत्मनेपदपक्षे प्रथयाञ्चक्रे प्रथयाञ्चक्राते प्रथयाञ्चक्रिरे प्रथयाञ्चकृषे प्रथयाञ्चक्राथे प्रथयाञ्चक्रिड्ढे प्रथयाञ्चक्रे प्रथयाञ्चकृवहे प्रथयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे प्रथयिता प्रथयितारौ प्रथयितारः प्रथयितासि प्रथयितास्थः प्रथयितास्थ प्रथयितास्मि प्रथयितास्वः प्रथयितास्मः आत्मनेपदपक्षे प्रथयिता प्रथयितारौ प्रथयितारः प्रथयितासे प्रथयितासाथे प्रथयिताध्वे प्रथयिताहे प्रथयितास्वहे प्रथयितास्महे लृटि परस्मैपदपक्षे प्रथयिष्यति प्रथयिष्यतः प्रथयिष्यन्ति प्रथयिष्यसि प्रथयिष्यत्थः प्रथयिष्यथ प्रथयिष्यामि प्रथयिष्यावः प्रथयिष्यामः आत्मनेपदपक्षे प्रथयिष्यते प्रथयिष्येते प्रथयिष्यन्ते प्रथयिष्यसे प्रथयिष्येथे प्रथयिष्यध्वे प्रथयिष्ये प्रथयिष्यावहे प्रथयिष्यामहे लोटि परस्मैपदपक्षे प्रथयतु प्रथयतात् प्रथयतां प्रथयन्तु प्रथय प्रथयतात् प्रथयतं प्रथयत प्रथयानि प्रथयाव प्रथयाम आत्मनेपदपक्षे प्रथयतां प्रथयेतां प्रथयन्तां प्रथयस्व प्रथयेथां प्रथयध्वं प्रथयै प्रथयावहै प्रथयामहै लङि परस्मैपदपक्षे अप्रथयत् अप्रथयत् अप्रथयताम् अप्रथयन् अप्रथयः अप्रथयतम् अप्रथयत अप्रथयम् अप्रथयाव अप्रथयाम आत्मनेपदपक्षे अप्रथयता अप्रथयेताम् अप्रथयन्त अप्रथयथाः अप्रथयेथाम् अप्रथयध्वम् अप्रथये अप्रथयावहि अप्रथयामहि ततः विधिलिङि परस्मैपदपक्षे प्रथयेत् प्रथयेतां प्रथयेयुः प्रथयेः प्रथयेतं प्रथयेत प्रथयेयं प्रथयेव प्रथयेम आत्मनेपदपक्षे प्रथयेत प्रथयेयातां प्रथयेरन् प्रथयेथाः प्रथयेयाथां प्रथयेध्वं प्रथयेय प्रथयेवहि प्रथयेमहि
ततः आशीलिङ्गि परस्मैपदपक्षे प्रथ्यात् प्रथ्यास्तां प्रथ्यासुः प्रथ्याः प्रथ्यास्तं प्रथ्यास्ता प्रथ्यासं प्रथ्यास्व प्रथ्यास्म आत्मनेपदपक्षे प्रथयिषीष्टप्रथयिषीयास्तां प्रथयिषीरन् प्रथयिषीष्ठाः प्रथयिषीयास्थां प्रथयिषीढ्वं प्रथयिषीय प्रथयिषीवहि प्रथयिषीमहि ततः लुङि तदेव सन्वद्भावात् इत्युपक्षे यतः पक्षद्वयम् आयातं खलु सन्वद्भावपक्षः एकः सन्वद्भावाभावपक्षः अतः सन्वद्भावपक्षे तत्र अपि प्रथत् अपि प्रथताम् अपि प्रथन् अपि प्रथः अपि प्रथतम् अपि प्रथता अपि प्रथम् अपि प्रथाव अपि प्रथाम इति परस्मैपदपक्षे आत्मनेपदपक्षे अपि प्रथता अपि प्रथेताम् अपि प्रथन्ता अपि प्रथथाः अपि प्रथेथाम् अपि प्रथध्वम् अपि प्रथे अपि प्रथावहि अपि प्रथामहि सन्वद्भावाभावपक्षे अपप्रथत् अपप्रथताम् अपप्रथन् अपप्रथः अपप्रथतम् अपप्रथता अपप्रथम् अपप्रथाव अपप्रथाम इति परस्मैपदपक्षे अपप्रथता अपप्रथेताम् अपप्रथन्ता अपप्रथथाः अपप्रथेथाम् अपप्रथध्वम् अपप्रथे अपप्रथावहि अपप्रथामहि इति आत्मनेपदपक्षे रूपाणि भवन्ति ततः लृङि परस्मैपदपक्षे अप्रथयिष्यत् अप्रथयिष्यताम् अप्रथयिष्यन् अप्रथयिष्यः अप्रथयिष्यतम् अप्रथयिष्यता अप्रथयिष्यम् अप्रथयिष्याव अप्रथयिष्याम आत्मनेपदपक्षे अप्रथयिष्यता अप्रथयिष्येताम् अप्रथयिष्यन्त अप्रथयिष्यथाः अप्रथयिष्येथाम् अप्रथयिष्यध्वम् अप्रथयिष्ये अप्रथयिष्यावहि अप्रथयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति ततः अग्रे कथयति मृदुं मृदयति अर्थात् मृदुम् आचष्टे इत्येतस्मिन् अर्थे तदेव मृदु इति इत्यस्मात् णिचि ततः तत्र किमित्युच्यते रभावः भवति खलु णिचि तत्र लोपः विधेयः टिलोपः ततः रभावः म्रदि इति धातुः जायते भाष्ये उक्ताः विषयाः अपि तत्र ज्ञातुं शक्यन्ते तत्र लटिपरस्मैपदपक्षे रूपाणि वदामः म्रदयति मृदयतः मृदयन्ति मृदयसि मृदयत्थः मृदयथः मृदयामि मृदयावः मृदयामः मृदुत्वस्य व्याख्यानम् अथवा आख्यानं करोमि अथवा करोति इति भावः ततः आत्मनेपदपक्षे मृदयते मृदयेते मृदयन्ते मृदयसे मृदयेथे मृदयध्वे मृदये मृदयावहे मृदयामहे एवं खलु ततः लिटि परस्मैपदपक्षे मृदयाञ्चकार मृदयाञ्चक्रुतुः मृदयाञ्चक्रुः मृदयाञ्चकर्थ मृदयाञ्चक्रुतुः मृदयाञ्चक्र मृदयाञ्चकार मृदयाञ्चकर मृदयाञ्चकृव मृदयाञ्चकृम ततः आत्मनेपद नैव भूलिटि मृदयां बभूव मृदयां बभूवतुः मृदयां बभूवुः मृदयां बभूविथ मृदयां बभूवथुः मृदयां बभूव मृदयां बभूव मृदयां बभूविव मृदयां बभूविम असिलिटि मृदयामास मृदयामासतुः मृदयामासुः मृदयामासिथ मृदयामासथुः मृदयामास मृदयामास मृदयामासिव मृदयामासिव आत्मनेपदपक्षे मृदयाञ्चक्रे मृदयाञ्चक्राते मृदयाञ्चक्रिरे मृदयाञ्चकृषे मृदयाञ्चक्राथे मृदयाञ्चकृढ्वे मृदयाञ्चक्रे मृदयाञ्चकृवहे मृदयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे
मृदयिता मृदयितारो मृदयितारः मृदयितासि मृदयितास्थः मृदयितास्थ मृदयितास्मि मृदयितास्वः मृदयितास्मः आत्मनेपदपक्षे मृदयिता मृदयितारो मृदयितारः मृदयितासे मृदयितासाथे मृदयिताध्वे मृदयिताहे मृदयितास्वहे मृदयितास्महे लृटिपरस्मैपदपक्षे मृदयिष्यति मृदयिष्यतः मृदयिष्यन्ति मृदयिष्यसि मृदयिष्यत्थः मृदयिष्यथ मृदयिष्यामि मृदयिष्यावः मृदयिष्यामः आत्मनेपदपक्षे मृदयिष्यते मृदयिष्येते मृदयिष्यन्ते मृदयिष्यसे मृदयिष्येथे मृदयिष्यध्वे मृदयिष्ये मृदयिष्यावहे मृदयिष्यामहे ततः लोटिपरस्मैपदपक्षे मृदयतु मृदयतात् मृदयतां मृदयन्तु मृदय मृदयतात् मृदयतं मृदयत मृदयानि मृदयाव मृदयाम आत्मनेपदपक्षे मृदयतां मृदयेतां मृदयन्तां मृदयस्व मृदयेथां मृदयध्वं मृदयै मृदयावहै मृदयामहै लङि परस्मैपदपक्षे अमृदयत् अमृदयताम् अमृदयन् अमृदयः अमृदयतम् अमृदयत अमृदयम् अमृदयाव अमृदयाम आत्मनेपदपक्षे अमृदयता अमृदयेताम् अमृदयन्त अमृदयथाः अमृदयेथाम् अमृदयध्वम् अमृदये अमृदयावहि अमृदयामहि ततः विधिलिङ्गि परस्मैपदपक्षे मृदयेत् मृदयेतां मृदयेयुः मृदयेः मृदयेतं मृदयेत मृदयेयं मृदयेव मृदयेम आत्मनेपदपक्षे मृदयेता मृदयेयातां मृदयेरन् मृदयेथाः मृदयेयाथां मृदयेध्वं मृदयेय मृदयेवहि मृदयेमहि आशीलिङ्गि परस्मैपदपक्षे मृद्यात् मृद्यास्तां मृद्यासुः मृद्याः मृद्यास्तं मृद्यास्ता मृद्यासं मृद्यास्व मृद्यास्म आत्मनेपदपक्षे मृदयीशीष्ट मृदयीषीयास्तां मृदयीषीरन् मृदयीशीष्ठाः मृदयीषीयास्थां मृदयीषीढ्वं मृदयीषीय मृदयीषीवहि मृदयीषीमहि ततः लुङि तत्र उक्तवान् खलु व्याख्याता किम् अबभ्रषदित्यादौ वृद्धेः पूर्वं पश्चात् वा टिलोपे अपि अग्लोपित्वान् न सन्वत्वम् इति भावः अतः एकविधमेव रूपं तत्र मूले कथयति खलु अमं मृदत् वदामः अमं मृदत् अमं मृदताम् अमं मृदन् अमं मृदः अमं मृदतम् अमं मृदत परन्तु मृदु पृथु इति उभयत्रापि नास्ति खलु भेदः यथा उकारः तत्र लक्षितः तद्वद् उकारः अत्रापि अन्ते अस्ति यथा तत्र नाम टिलोपविचारः तद्वद् अत्रापि अस्ति सर्वविधमपि नाम तत्र उलोपपक्षे अग्लोपित्वं भवति तदभावपक्षे अनग्लोपित्वं भवति इति सर्वोऽपि विचारः पूर्वदेव अस्ति खलु अतः पूर्वदेव अत्रापि रूपद्वयम् उपतिष्ठेत मूले तु अमं मृदत् इति सामान्यतया उक्तम् इति भाति एवं खलु अतः व्याख्यात्रा अत्र यदुच्यमानं वर्तते तस्य सङ्गतिः तु द्रष्टव्या न वा न सम्यगेव कथयति यतः अत्र तु भृशशब्दविषये खलु कथयन् अस्ति एषः भृशशब्दस्तु उकारान्तः नास्ति सम्यक् अहमेव भ्रान्तः अतः सम्यक् अस्ति सर्वं यतः भृशशब्दे तु तादृशी स्थितिः नास्ति तस्य तु अग्लोपित्वमेव भवति अनग्लोपित्वाय तत्र अवसरः एव नास्ति एवं यतोहि तत्र तु अकारः एव अस्ति उकारान्ताभावात् तत्र वृद्धिविकल्पविचारः न प्रवर्तते एव सम्यक् परन्तु अमं मृदत् इत्यत्र तु अपप्रथत् इति वदेव व्यवस्था अतः द्विधा अत्र रूपं ज्ञातव्यं लुङि समीचीनम् अतः लुङः आरभ्य अत्र रूपाणि लुङि लृङि च रूपाणि वयम् अग्रिमे पाठे पठिष्यामः अग्रे व्याख्यायां मूले च के सन्ति विशेषाः तान् विशेषानपि वयम् अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवं
तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र तिङन्ते नामधातुप्रकरणस्य अस्माकं क्रमे 19 एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।